अविश्रान्तं तिष्ठन् नगृतकवचः कन्दरपुडी कुडीरान्धः प्रौढां नगरुजि सडालीं प्रकटयन् प्रचण्डं गण्डत्वं नयतु मम कामाक्षितरसा तमो वेदण्डेन्द्रं तव चरणकण्डीरवपदिः पुरस्तात् कामाक्षी प्रचुररसमागण्डलपुरी पुरन्द्रीणां लास्यं तव ललितमालोक्य शनगैः नगश्रीभिः स्मेरा बहुविधनुधेनूपुररवैः चमत्कृत्या शङ्गे चरणयुगली चाडुरजनाः सरोजं निन्दन्ति नगकिरणकर्पूरशिशिरा निषिक्तामारारेः मुकुटशशिरे गाहिमजलैः स्फुरन्ति कामाक्षी पुडरुचिमये पल्लवजये तवादत्ते मैत्रीं पदिकसुदृशा पादयुगली नदानां सम्प्रत्येः अनवरतमाकर्षणजपः प्ररोगः संसार प्रसरगदिमा स्तम्भनजपः त्वदीयः कामाक्षी स्मरकर मनोमोहनजपः पडीयान्नः पायाद् पदनलिनमञ्जीरनिनदः विदन्वेदानादे मम शिरसि कामाक्षि कृपया पदाम्बोजन्यासं पशुपरिमृडप्राणदैदे पिबन्धो यन्मुद्रां प्रगणमुपकम्बा परिरस्परिसरं दृशानानन्द्यन्ते नलिनभवनारायणमुगाः प्रणामोद्यद्बृन्दारग मुकुटमन्दारगलिगा विलोलल्लोलम्ब नगरमयधूमप्रचुरिमा हृदीत्तः पादाब्ज द्युतिविदधि पाडल्यलहरी कृशानुः कामाक्ष्या मम दगदु संसारविभिन्नम् फलच्छस्यैः रक्षादिवशिषु सदृच्छैः तव नगैः जिगृच्छुद्रच्छत्वं सरसिरुगभिक्षुत्वकरणे क्षणान्मे कामाक्षी क्षविदवसंक्षोभगरिमा वचोः वैजक्षण्यं चरणयुगली पश्मलयदाद् समन्दात् कामाक्षी क्षदधिमिरसन्धानसुभगान् अनन्दाभिर्भाभिः दिनमनुदिगन्धान् विरजयन् अहं दायागन्धा मम जडिमदन्दावलरिपुः विबिन्दां सन्तापं तव चरणचिन्तामणिरसौ ददानो भास्वत्वाम् अमृतनिलयो लोकितवपुः विनम्राणां सौम्यो गुरुरभिकवित्वं च कलयन् गदौ मन्दो गङ्गाधरमहिषि कामाक्षि भजदाम् तमः केतुर्मादः तव चरणपद्मो विजयते नयन्तीं दासत्वं नलिनभवमुख्यान् असुलभ प्रधानाद्दीनानाम् अमरतरु दौर्भाग्यजननीं जगज्जन्मक्षेमक्षय विदुषु कामाक्षि पदयोः दुरीणामिष्टे कस्तव वनिदुमाहो पुरुषिकां जनोऽयं सन्दप्तो जननि भवचण्डांशु किरणैः अलब्ध्वैगं शीतं कणमपि परज्ञानपयसः तमो मार्गे पाण्डस्तव जडिति कामाक्षि शिशिरां पदाम्बोजच्छायां परमशिवजाये मृगयते
जगत्यम्ब श्रीमन्नगकिरणचीनां सुगमयं विधानं विप्राणे सुरमुगुडसङ्घट्टमसृणे निजारुण्यक्षौमा स्तरणवदि कामाक्षि सुलभा उदैः संविन्नादि तव चरणमाणिक्यभवने प्रदीमग कामाक्षि स्फुरिततरुणादित्यकिरणश्रियो मूलद्रव्यं तव चरणमद्रीन्द्रतनये सुरेन्द्राशामा पूरयदि यदसौ द्वान्दमखिलं दुनीदे दिग्भागानभिज मगसा पाडलयदे महाभाष्यव्याख्या पडुशयनमारोपयति वा स्मरव्याभारेष्या पिशुननिडिलं कारयति वा द्विरेफाणामध्यासयति सततं वा दिवसतिं प्रणम्रान् कामाच्याः पदनलिनमाहात्म्यगरिमा विवेगाम्बग शोधग स्नपनपरिपाडी शिशिरिदे समीभूते शास्त्र स्मरणकलसङ्घर्षणवशात् सदां छेदग क्षेत्रे भवति तव कामाक्षि चरणग महासंवित्सस्य प्रगरवर बीजानि गिरिसुते ददानो मन्दार स्तवक परिपाडीं नगरुजा वगन्तीर्थाकाशोणा गुलिपडल चाम्बेयकलिकाम् अशोकोल्लासं नग प्रजुरयतु कामाक्षि चरणो विगासी वासन्दग समयैव दे सर्वदयिदे नगां सुप्राजुर्य प्रसुमरमरालीदवलिदग पुरन्मञ्जीरोध्यन् मरगदमगग शैवलयुदग भवत्याग कामाक्षि स्फुटचरणपाडल्यकपटः नदग शोणाभिख्यो नगपदितनूजे विजयदे दुनानां पङ्कौगं परमसुलभं कण्टककुलैः विकासव्यासङ्गं विददद पराधीनमनिशं नगेन्दुज्योत्स्नाभिः विशदरुचि कामाक्षि निधरा असामान्यं मन्ये सरसिजमिदं ते पादयुगम् करीन्द्राय दृह्यत्यलसगति लीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्बोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां शान्तानां कथमनिशमस्मै प्रगयते निरस्ता शोणिम्ना चरणकिरणानां तव शिवे समिन्दाना सन्ध्या रुचिरजलराजन्यतनये असामर्थ्यादेनं परिभवितुमेतत्समरुजा सरोजानां जाने मुकुलयदि शोभां प्रतिदिनम् उपादिच्छद्दाक्ष्यं तव चरणनामा गुरुरसौ मरालानां सङ्गे मसृणगदिलालित्यशरणौ अधस्ते निस्तन्द्रं नियतममुना सख्यपदवी प्रपन्नं पादोजं प्रतिददति कामाक्षि कुतुकम् ददानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः द्विजादिशस्लाघा विदिषु विददद्भिर्मुकुलदां नजो मिश्रैः पद्मैर्नियतमपि कामाक्षि पदयोः विरोधस्ते युक्तो विषमचरवैरिप्रियतमे कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणजनौ विबन्नानां श्रीमन् नलिनमसुनौ शोणकिरणौ
मुनीन्द्राणामन्दग करणशरणौ मन्दशरणौ मनोज्ञौ कामाच्या दुरितकरणौ नौमि चरणौ परस्मात् सर्वस्मादभिज परयोर्मुक्तिकरयोः नगश्रीशुद्धोष्णा कुलिददुलयोः ताम्रदलयोः निलीये कामाच्या निगमनुदयोः नागिनदयोः निरस्त्रप्रोन्मीलन् नलिनमदयोरेव पदयोः स्वभावादन्योन्यं किसलयमभीदं तव पदं हृदिम्ना शोणिम्ना भगवति ददादे सदृशदां वने पूर्वस्य च सततमवने किं तु जगदां परस्येत्यम्बेदग स्फुरदीर्घि कामाक्षि सुधियाम् कदं वाचालोऽपि प्रगणमणिमञ्जीरनिनदैः सदैवानन्दार्द्रान् विरचयति वाचं यमजनान् प्रकृत्यादेशोण च विरविजकामाक्षि चरणो मनीषानैर्मल्यं कदमिव नृणां मांसलयदे चलतृष्णाबीजी परिजलनपर्याकुलदया मुहुर्भ्रान्तकस्तान्तक परमशिव वामाक्षि परवान् तिदिर्षु गो कामाक्षि प्रजुरधर कर्माम्बुधिममुं कदाहं लप्स्येदे चरणमणिसेतुं गिरिसुते विशुष्यन्त्यां रत्ना सरिदि दुरितग्रीष्मसमयप्रभावेण क्षीणे सदि मम मनः केकिनिषुजा त्वदीयग कामाक्षि स्फुरितचरणाम्बोधमहिमा नभो मासाडोभं न गपदि सुदे किं न कुरुदे विनम्राणां चेदो भवनवलभीसीं निधरणप्रदीपे प्राकाश्यं ददति तव निर्दूतमसि असीमा कामाक्षि स्वयमलघुदुष्कर्मलगनी विगूर्णन्ति शान्तिं शलभपरिपाडीव भजते विराजन्ति शुक्तिर्नगकिरणमुक्ता मणितदेहे विपत्पादो राशो करिरविनराणां प्रणमदां त्वदीयग कामाक्षि ध्रुवमलघुभग्निर्भववने मुनीनां ज्ञानाग्नेये अरनिरयम् अङ्घ्रिर्विजयते नमस्तैः संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्री सुललितविभञ्जीकलरवैः भवत्या बिन्दानो भवगिरिकुलं जृम्बिततमो बलद्रोही मादग चरणपुरुहूतो विजयते वसन्तं भक्तानामपि मनसि नित्यं परिलसद् घनच्छायापूर्णं शुचिमपि नृणां तापशमनं नगेन्दु ज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याः चरणमधिकाचर्यकरणं कवीन्द्राणां नानाबणिदिगुणचित्रीकृतवजग प्रपञ्चव्यापार प्रकटनकला कौशलनिधिः अधः कुर्वन्नब्जं सनकभृगुमुख्यैर्मुनिजनैः नमस्यः कामाक्ष्याः चरणपरमेष्टि विजयते भवत्याः कामाक्षि स्फुरितपदपङ्गेरुगभुवा परागाणां पूरैः परिकृतकलङ्कव्यधिकरैः नदानाम् आमृष्टे हृदयमुकुरे निर्मलरुचिः प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादाद् किसलयमरण्यान्तरमगाद् परं रेखारूपं कमलममुमेवाश्रितमभूत्
जिदानां कामाक्षी हृदयमभियुक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः गृहीत्वा यादात्यं निगमवजसां देशिककृपा कडाक्षार्कज्योतिः शमिदममदा बन्धतमसः यदन्ते कामाक्षी प्रतिदिवसमन्तर्दृढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः जडानाम् अप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्दश्माभृत् घुमुघुमिद सिन्धुप्रतिबडाः प्रसन्नाः कामाक्षी प्रसवमदरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रगतिपरिपक्वाः वनितयः लगन्नप्यश्रान्तं मधुरनिनदम् अंसकमसौ तमेवादकर्तृं किमिव यददे केलिगमने भवस्यैवानन्दं विदददपि कामाक्षि चरणो भवत्याः तद्रोहं भगवति किमेवं विजनुदे यदत्यन्तं दाम्यति अलसगति वार्ता स्वपि शिवे तदेतत् कामाक्षी प्रकृतिमृदुलं ते पदयुगं किरीटैः सङ्घट्टं कदमिव सुरौगस्य सगदे मुनीन्द्राणामास्ते मनसि जगदं सूजिनिशिते मनोरङ्गे मध्ये विबुधजनसम्मोदजननी सरागव्यासङ्गं सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षी प्रकटयतु लास्यप्रकरणम् जनन्मञ्जीराधे चरणयुगली नर्तकवधूः परिष्कुर्वन्मादग पशुपतिकबर्धं चरणराड पराजां हृत्पद्मं परमवनिदीनां च मुकुटं भवाक्ये पादोदौ परिहरतु कामाक्षि ममदा पराधीनत्वं मे परिमुषितपादोजमहिमा प्रसूनैः सम्पर्कादमरतरुणी कुन्दलभवैः अभीष्टानां दानाद् अनिशमपि कामाक्षि नमदां स्वसङ्गात् कङ्गेली प्रसवजनकत्वेन च शिवे त्रिधा दत्ते वार्तां सुरविदिपादो गिरिसुते मगामोघस्तेन व्यधिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशं सरागशोद्रेगात् सततमपि कामाक्षि तरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वादुङ्कारं विषयलगरीशालिगणिगा समाद्वान्द्यश्रान्तं हृदयसुखपोदं जननि मे कृपाजाले पाले क्षणमगिषि कामाक्षिरभसाद् गृहीत्वारुन्धीदागा तव पदयुगली पञ्जरपुटे दुनानं कामाक्षि स्मरणलवमात्रेण जडिमा जरप्रौढीं गूढ स्थितिनिगमने कुञ्जकुहरे अलभ्यं सर्वेषां कतिजन लभन्ते सुहृदिनग चिरादन्विष्यन्तग तव चरणसिद्धौषधमिदम् धनन्मञ्जीराभ्यां ललितगमनाभ्यां सुहृदिनां मनोवास्तव्याभ्यां मदिदतिमिराभ्यां नगरुजां निदेयाभ्यां पत्यां निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नवीनमृदुलाभ्यां गिरिसुते सुरागे रागेन्दु प्रतिनिधिमुखे पर्वतसुते
चिरालभ्ये भक्त्या समदनजनानां परिषदा मनोभृङ्गो मत्कः पदकमलयुग्मे जननिधे प्रगामं कामाक्षि त्रिपुरगणवामाक्षि रमदाम् शिवे संवित्पाशैः शशिजगलचूडप्रियतमे शनैर्गत्या गत्या जिदसुरवरेभे गिरिसुदे यदन्दे सन्दस्ते चरणनलिनालानयुगले सदा बद्धुं चित्त प्रमदकलियूदं दृढतरम् यशग सूदे मादग मधुरकविदां पश्मनयदे श्रियं दत्ते चित्ते कमपि परिपाकं प्रदयदे सदां पाशग्रन्थिं शिथिलयदि किं किं न कुरुदे प्रपन्ने कामाक्ष्याः प्रणति परिपाडी चरणयोः मनीषां माहेन्द्रीं खगुभमिव दे कामविदशां प्रदत्ते कामाक्ष्याः चरणकरुणादित्यकिरणः यदीये सम्पर्के धृतरसमरन्दा कवयदा परिपाकं दत्ते परिमलवदी सूक्तिनलिनी पुरामाराराधिः पुरमजगदम्बस्तवशदैः प्रसन्नायां सत्यां त्वयि तुगिनशैलेन्द्रतनये अधस्ते कामाक्षि स्फुरतु तरसा कालसमये समायादे मादग मम मनसि पादाब्जयुगलम् पदद्वन्द्वं मन्दं गदिषु निवसन्तं हृदि सदा गिरामन्दे भ्रान्तं कृतकरहितानां परिभृडे जनानाम् आनन्दं जननि जनयन्तं प्रणमदा त्वदीयं कामाक्षि प्रतिदिनमहं नौमि विमलम् इदं यग कामाक्ष्याः चरणनलिनस्तोत्रशतकम् जपे नित्यं भक्त्या निखिलजगदाह्लादजनकम् स विश्वेषां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्वा भोगान् परिणमति चिद्रूपकलया इति श्रीमूककविः सार्वभौमकृतौ पञ्चशत्यां पादारविन्दशतकं सम्पूर्णम्।